ऋणानुबन्धाः। लोहमार्गस्थानके स्वस्य प्रवासस्यूतं गृहीत्वा अहं भार्यया सह रेलयानस्य प्रतीक्षां कृतवान्। अचिरात् एव रेलयानम् आगतं। तदा सर्वे प्रवासिनः विक्रेतारः याने आगच्छन्। अहमपि आवयोः आसनक्रमाङ्कम् अन्वेषितवान्। मम आसनात् तस्याः आसनं किञ्चित् दूरम् आसीत्। तां तत्र प्रेषयित्वा अहं मम आसने उपविष्टवान्। वातायन आसनात् आनन्दितवान्। ततः अखिलं स्थानकं दृष्टं मया। किञ्चित् कालात् पूर्वं यत् स्थानकं कोलाहलपूर्णम् आसीत् तत् इदानीं शान्तं भूतं। तदा एव मत्समीपे एकः प्रवासी आगच्छत्। आसनस्य उपरि मया स्थापितं स्यूतं निस्सार्य सः निजस्यूतं तत्र स्थापितवान्। मम रोषपूर्णां दृष्टिं दुर्लक्ष्य सः आसने उपविष्टवान्। अरे, अस्य पितुः रेलयान अस्ति वा? अस्तु भोः, मया अपि धनं दत्त्वा आसनं लब्धं, न तु विनामूल्यम् इति विचिन्त्य अहं संयमेन उपविष्टवान्। क्षणद्वयोत्तरं सः मनुजः पादौ प्रसार्य शरीरं शिथिलीकृत्य उपाविशत्। रेलयानं शनैः शनैः प्रस्थितम्। नमो नमः। श्रीमन्, नाम किं भवतः? तेन पृष्टं, किन्तु अहं नैव प्रत्युक्तवान्। अपरिचितेन सह सम्भाषणस्य न कापि आवश्यकता। रे मन्दबुद्धे, मर्यादां पालयतु श्रीमान्। आवाम् अपरिचितौ भवान् मन्दबुद्धि इति कं वदति? उत्तमं। श्रवणेन्द्रियं दोषरहितम्। अर्थात् मया पृष्टः प्रश्नः भवता दुर्लक्षितः। किमर्थं भोः? महोदय, मम नाम वामन रानडे इति। इदं तु शोभनं नाम अस्ति, न किमपि लज्जास्पदम्। अनियतम् अस्ति चेत् कष्टकारकम्। अस्तु, मम नाम विशालसहस्रबुद्धे। अयं मनुष्यः स्वस्य नाम कथयित्वा वृत्तपत्रं पठितुम् आरब्धवान्। रेलयानं सवेगं प्राचलत्। सर्वे प्रवासिनः निजलीलासु मग्नाः आसन्। कोऽपि निसर्गसौन्दर्यम् अनुभूतवान्। केचन जनाः वार्तालापं कृतवन्तः। वृद्धाः, युवकाः, बालकाः, नैके प्रकारकाः प्रवासिनः आसन्। रेलयाने लघु उद्योजकाः अपि प्रविष्टवन्तः। बालानां कृते क्रीडनकाः, युवतीनां कृते आभूषणानि, युवकानां कृते कार्यालये उपयुक्तानि वस्तूनि, एतेषां घटकानां क्रयविक्रयः प्रावर्तत। तन्मध्ये एकः खाद्यविक्रेता सहस्रबुद्धे महोदयेन दृष्टः। रानडे महोदय, वडापाव् रोचते वा? रोचते। मत्कृते अपि क्रीणातु। मह्यं रोचते, किन्तु सम्प्रति न क्रीणामि। किमर्थं भोः? एकवारमेव मानवजन्मः प्राप्नुमः। अस्मिन् जन्मनि सर्वाः इच्छाः पूर्णीकुर्युः। वृथा धनचिन्ता हानिकारका। केनापि उक्तं वा, यावत् जीवनं सुखं जीवेत्, ऋणं कृत्वा घृतं पिबेत्। भस्मीभूतस्य देहस्य पुनरागमनं कुतः? अस्य महोदयस्य तत्त्वज्ञानवर्गः प्रचलति। तत्पूर्वं तस्य मुखं पिधातुम् अहं खाद्यपदार्थं क्रीत्वा तस्मै दत्तवान्। यद्यपि रुचिवर्धकः एषः पदार्थः मह्यं रोचते, तथापि अस्मिन् क्षणे तु सा इच्छा मया नियन्त्रिता। सः तु सानन्दम् अखादत्। अधुना तत्र दुर्लक्ष्यं कृत्वा अहं झटिति नयनौ निमील्य निद्रां नाटितवान्। सः तु बहिः अन्धकारे अपि निसर्गसौन्दर्यम् अनुभूतवान्। क्षणद्वयोत्तरम् अहं दूरस्थां मम भार्यां चिह्नेन आहूतवान्। तां चिह्नेन एव सूचितवान् यत् तत्र उपविष्टं युवकम् अत्र प्रेषय। अहं तस्य आसने आगच्छामि। भार्या विरहदग्धः अस्ति वा? सहस्रबुद्धे महोदयेन आवयोः साङ्केतिकं सम्भाषणं दृष्टमेव। मम एकः प्रयत्नः विफलीभूतः। भार्यया सह तु प्रतिदिनं निवसति, अद्य मित्रेण सह प्रवसतु। अयम् उपदेशः अस्मात् मित्रात् मया लब्धः। का गतिः? अग्रिमं कलाकत्रयं तस्य वृथा जल्पनं प्रचलितं। तत्र राजनीतिः, चित्रपटनिर्मितिः, योगासनानि, कला, शास्त्र, वाणिज्यक्षेत्राणि
इतिहासः एषु अगणितेषु विषयेषु तेन मौलिकाः मल्लिनाथीटीकाः प्रस्तुताः। समाप्ते विषये सति व्यर्थमस्ति इति उक्त्वा अथवा केवलं विहस्य विषयस्य समापनं कुर्वन्नासीत्। अगतिकः अहम् अधुना भार्यायाः आसनस्य समीपं गतवान्। तया दत्तं पाथेयपात्रं गृहीत्वा पुनः आगतवान्। तत्प्रपश्य सः सहस्रबुद्धिः अपि भोजनम् आरब्धवान्। अत्र अपि अगतिकतायाः परमोच्चबिन्दुः आसीत्। सः एकं साररोटिकायुक्तं कवलम् इति शब्दीकृत्वा अखादत्। तं कवलम् इति कृत्वा गिलं कृतवान्। तदनन्तरं तेन स्वस्य कृष्णौ ओष्ठौ श्वेतदध्ना रेखाङ्कितौ। इदं दृष्ट्वा तु मम बुभुक्षा अपि नष्टा जाता। का गतिः? सत्वरं भोजनं समाप्य पुनः नयनौ निमील्य अहम् उपविष्टवान्। भवान् भोजनोत्तरं नामस्मरणं करोति वा? रामनाम पठति उत किमपि स्तोत्रम्? त्वादृशः दैत्यः न कमपि त्रस्तं करोतु, इयमेव प्रार्थनां करोमि। अहं मनसि एव प्रत्युक्तवान्। अचिरात् एव आसनपर्यङ्कम् उपरि कृत्वा तत्र शवासनं कृतवान्। तद्दृष्ट्वा सहस्रबुद्धे महोदयः अपि जृम्भां नाटयित्वा तस्य आसनपर्यङ्कम् उपरि कृतवान्। शनैः शनैः रेलयाने अन्धकारः भूतः। अयं मनुष्यः तु मम निद्रायाम् अपि व्यत्ययः भूतः। व्याघ्रगर्जना इव तस्य घोरिका आसीत्। आरात्रि निद्रायां व्यत्ययः आगतः, अतः तस्मै अहं प्रक्षुब्धवान्। रे निर्लज्ज, कोऽसि त्वं? जगन्मित्रमसि वा? कापि समस्या अस्ति वा? सम्बन्ध इव गृहीतः माम्। अविवाहिता असि वा? तर्हि मह्यं किमर्थं त्रस्तं करोषि? यः प्रभृतिसंयमः कृतः मया, अधुना पर्याप्तम्। एकम् अक्षरमपि ब्रवीषि चेत् चलतः यानात् बहिः क्षिपामि। मम रौद्रावतारं दृष्ट्वा इतरे जनाः अपि भयभीताः। मम भार्या मां शान्तं कृतवती। अधुना अखिलः विभागः शान्तः आसीत्। कलाकद्वयोत्तरं शेगावस्थानकम् आगतं। तदा सः राहुः अपि ततः तूष्णीं निर्गतवान्। अहमपि भार्यया सह स्थानकात् बहिः आगतवान्। प्रथमं तु आवां मम अग्रजस्य गृहम् आगतवन्तौ। तस्य कन्यायाः कृते वरसंशोधनं कृत्वा छायाचित्रं प्रपश्य तैः एकाय युवकाय विवाहसम्मतिः दत्ता। अद्य तस्य युवकस्य गृहम् अल्पोपहारार्थं वयं सर्वे प्रस्थितवन्तः। तत्र अस्माकं समीचीनं स्वागतं भूतम्। अचिरात् एव वरपिता प्रधानप्रकोष्ठे आगतवान्। तं वरपितरं दृष्ट्वा तु अहम् उष्माघातम् अनुभूतवान्। हे देव, हे राम, अधुना किं कुर्यात्? तत्र स्थितः भावी श्वशुरः मम जीवने प्रविष्टः राहुः। तस्यां रेलयात्रायां सह यात्री आसीत्